अथ मन्युसूक्त पठनं करिष्ये। ॐ यस्ते मन्यो वेदद्वद्रसायकसः ओजः पुष्यति विश्वमानुषक् साह्यामदा समाद्यन्त्वया युजा सहस्कृतेन सहसा सहस्वता मन्युरन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विषयीलते मानुषेर्या पाहिनो मन्यो तपसा सजोषाः अभिमन्यो तवसस्तवीयान् तपसा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसोऽन्याभरा त्वं नः त्वं हि मन्यो अभिभूत्योजा स्वयं भूर्भामो अभिमातिशाहः विश्वचर्षणिः सहोरिः सह वानस्मास्वोजपृतनासु देहि अभागः सन्नपपरेतो अस्मि तव क्रत्वा तविषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जिहीलाहं स्वातनोर्फलदेयायमेहि अयन्ते अस्म्युपमेह्यर्वान् प्रातीचीनः साहुरे विश्वधायः मन्यो वद्रिन्नभिमामावावृत्सहनावदस्योन् ऋतभोद्यापेः अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्गनावभूरि जुहोमीथे धरुणं मध्वो अग्रमुभाऊपांशु प्रथमापीभावा त्वया मन्यो सरथमारुजन्तो हर्षमाणासो दृशितामारुत्वः तिग्मेषा वायुधा शंशिषाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरेव मन्यो त्रिषिता साहस्वसेनाग्निर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभाजस्व वेद ओजो मिमानो मिमृदो अनुदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् वृणन् प्रामृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारो रुद्रे वशीवशं नयस एकजत्वम् एको बहूनामासि मन्यवीळुतो विषं विषं युधये शंशिषाधि अकृत्तरत्वया युजा वयं जुमन्तं घोषं विजयाया कृण्महे विजयशकृतिन्द्र इवानबभ्रभूस्माकं मन्यो अधिपा भवेह प्रियन्ते नामा सहुरे गृणीमसि विद्वांसमुत्सायता बभूता आभूत्या सहजा वज्रसायकसहो विवश्य विभूत उत्तरम् क्रत्वा नो मन्यो सह मेध्ये धीमः धनस्य पुरुहूत संसृषे संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधाना हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम्। हरिः ॐ।